साधकं कलाधरावतं सकं विलासि लोकरक्षकं अनायकैकनायकं विलासिते भदैत्यकं नाशुभाशुनाशकं नमामितं विनायकम्। नेतरातिभीकरं नवोदितार्कवास्वरं नवत्सुरारिनिर्जरं नताधिकापदुर्धरं सुरेश्वरं निरेश्वरं गजेश्वरं गणेश्वरं माहेश्वरं तमाशये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरे दरोदरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनातिमार्जनं चिरन्तनोति भाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। कान्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय चिन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरण गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमाभ्युभैति सोचिरात्।